त्रयम् नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरण सिद्धांत कौमुदीयम् विरच्यते। प्रकृति भाव प्रकरणे कृतप्रवृत्त्याः अचि नित्यम् इति सूत्रम् आदौ पठितम्। कृताः प्रवृत्त्याश्च अचि परे प्रकृत्या स्युः इति तस्य अर्थः उक्तः। ततः कुत्र कृतः भवति इति विषये कानिचन सूत्राणि अवलोकितानि। इतः परं प्रगृह्य संज्ञा कुत्र, प्रगृह्य संज्ञा विधाय कानि कानिचन सूत्राणि अष्टाध्याय्यां वर्तन्ते। गतपाठे तानि सूत्राणि दर्शितानि, तानि सूत्राणि सम्प्रति पश्यामः। एवञ्च प्रगृह्य संज्ञा विधायकानि सर्वाण्यपि सूत्राणि अत्र वर्तन्ते। प्लुतविधायकानि सर्वाणि सूत्राणि अस्मिन् प्रकरणे न आसन्, किन्तु प्रगृह्यसंज्ञाविधायकानि सर्वाण्यपि सूत्राणि अत्रैव वर्तन्ते। प्रगृह्याः अचि परे प्रकृत्या भवति, अर्थात् तत्र सञ्चिकार्यं न भवति। तत्र आदिमं सूत्रम् ईदूदे द्विवचनं परगृह्यम् इति। अर्थः वर्तते ईदूदेदन्तं द्विवचनं प्रगृह्य संज्ञं स्यात्। अत्र द्विवचनम् इति वर्तते, एवञ्च ईकारान्तं द्विवचनं, द्विवचनम् इति विशेष्यम्। ईत् ऊत् एत्, ईदन्तम् ऊदन्तम् एदन्तम् इति विशेषणम्। ईदन्तं द्विवचनम्, ऊदन्तं द्विवचनम्, एदन्तं द्विवचनम्। प्रगृह्यसंज्ञां प्राप्नोति द्विवचनम् इत्यनेन। तत्र द्विवचनप्रत्ययः एकवचनं द्विवचनं बहुवचनम् इति, रामः रामो रामाः, रामः इति एकवचनं, रामो इति द्विवचनम्, रामाः इति बहुवचनम् इत्येवं वदामः। अतः अत्र द्विवचनम् इत्यनेन द्विवचनप्रत्ययः गृह्यते, ईकारान्तं द्विवचनं प्रगृह्यसंज्ञां प्राप्नोति। उदाहरणार्थं हरी एतौ इति वर्तते। हरी इत्यत्र हरिशब्दः इकारान्तः, हरिः हरी हरयः। एवञ्च प्रथमाविभक्तौ द्विवचने हरी इति रूपम्। अत्र वस्तुतः अयं प्रत्ययः औ इति, किन्तु अत्र इकारः औकारः द्वयोः स्थाने ई इति आदेशः भवति, दीर्घः आदेशः। अतः हरि औ इति आसीत्, इकारः औकारः द्वयोः स्थाने ईकारादेशः। इदानीं हरि इति रूपं सिद्धम्। अस्य आदेशभूतस्य ईकारस्य प्रत्ययत्वमस्ति। किमर्थं? सः औ इत्यस्य स्थाने, औ इत्यस्य प्रत्ययत्वम् आसीत्, तस्य स्थाने अयम् आदिष्टः, अतः अस्यापि प्रत्ययत्वमस्ति। अयं द्विवचनप्रत्ययः, औ इति द्विवचनप्रत्ययः, तस्य स्थाने आदिष्टः इति कारण अयमपि द्विवचनप्रत्ययः एव। एवञ्च अस्य प्रगृह्यसंज्ञा भवति, ईकारान्तं द्विवचनमस्ति, दीर्घः ईकारः वर्तते, द्विवचनप्रत्ययः अपि अयं,
ईकारान्तं द्विवचनम् इत्यस्य इत्यतः ई इत्यस्य प्रगृह्य संज्ञा तस्मात् अचि परे प्रकृति भावः भवति अतः हरि एतौ इति उदाहरणं दत्तम् एवञ्च एतौ एकारः वर्तते अच् अचि परे प्रकृति भावः भवति अत्र यण् सन्धिः न भवति हरि एतौ इति रूपं न सिद्ध्यति इदम् ईकारान्त द्विवचनस्य उदाहरणम् एवम् ईकारान्तं द्विवचनं प्रगृह्य संज्ञां प्राप्नोति ऊकारान्तस्य उदाहरणं दत्तं विष्णु इति विष्णु इत्यत्रापि विष्णुः विष्णु विष्णुशब्दस्य प्रथमा विभक्तिः द्विवचनम् अत्रापि विष्णु औ इत्येव औ इति प्रत्ययः किन्तु पूर्वं यथा दृष्टम् उकारः औकारः द्वयोः स्थाने अपि ऊ इत्येव आदेशः भवति अतः अस्य आदेशस्य द्विवचनप्रत्ययत्वम् अस्ति औकारस्य स्थाने अपि अयं वर्तते इत्यतः किञ्च ऊकारान्तं द्विवचनम् ऊ इति अस्य प्रगृह्यसंज्ञा तस्मात् अचि परे प्रकृतिभावः सन्धिकार्यं न भवति एवञ्च विष्णु इमौ इत्येव रूपम् एकारान्तद्विवचनं तस्य उदाहरणं गङ्गे इति गङ्गा शब्दः आकारान्तः गङ्गा गङ्गे द्विवचनरूपं गङ्गे इति भवति अत्रापि गङ्गा ई इति आसीत् पूर्वम् उभयोः स्थाने एकारादेशः भवति आकारः ईकारः अनयोः स्थाने गुणसन्धिः एकारः इति गङ्गे इति रूपं जातम् अस्य आदेशस्य द्विवचनप्रत्ययत्वम् अस्ति ईकारस्य स्थाने आगतः ईकारः प्रत्ययः तस्य स्थाने अयम् आदिष्टः इत्यतः अस्यापि द्विवचनप्रत्ययत्वम् अस्ति अतः इदम् एकारान्तं द्विवचनं तस्य प्रगृह्यसंज्ञा तस्मात् अचि परे प्रकृतिभावः अतः सन्धिकार्यं नास्ति गङ्गे अमु इत्यत्र एतयवायावः इति अयादेशः न भवति प्रगृह्यसंज्ञा सम्पूर्णशब्दस्य वा सम्पूर्णशब्दस्य नास्ति द्विवचनम् इति प्रत्ययस्य संज्ञा द्विवचनप्रत्ययः भवति अतः प्रत्ययस्य एव प्रगृह्यसंज्ञा द्विवचनान्तस्य इति न उक्तं वृत्तौ अपि तथा नास्ति द्विवचनान्तं प्रगृह्यम् इति नास्ति अतः प्रत्ययस्य एव प्रगृह्यसंज्ञा तस्मादचि परे प्रकृतिभावः भवति अस्तु एवञ्च ईदूदेदन्तं द्विवचनं प्रगृह्यसंज्ञां प्राप्नोति इदम् आदिमं सूत्रं प्रगृह्यसंज्ञाविधायकं सूत्रं तस्मात् अचि परे प्रकृतिभावः सन्धिकार्यं न भवति अन्यदपि उदाहरणं दत्तं पचेते इमौ इति इदं सर्वं सुबन्तस्य उदाहरणं हरि विष्णु गङ्गे इति पचेते इति तिङन्तस्य उदाहरणमपि दत्तम् पचते पचेते पचन्ते पच इति धातुः उभयपदि आत्मनेपदप्रत्ययः क्रियते चेत् द्विवचने पचेते इति रूपम् अत्र अयम् अस्यापि द्विवचनसंज्ञा अस्ति सुप्रत्ययेषु अपि द्विवचनसंज्ञा अस्ति तिङ्प्रत्ययेषु अपि वर्तते अतः अत्र पचेते इमौ इत्यत्रापि प्रत्ययस्य प्रगृह्यसंज्ञा वर्तते इति कारणात् अचि परे प्रकृतिभावः
अस्तु अत्र तु एकारान्त प्रत्ययः वर्तते पचेते इत्यत्र इते इति प्रत्ययस्य अंशः पच इते उञ्च एका एदन्तं द्विवचनम् इते इति एकारान्त द्विवचन प्रत्ययः एतस्य प्रगृह्य संज्ञा तस्मादचि परे प्रकृति भावः अस्तु इदानीम् अत्र कश्चन प्रश्नः मणिवोष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इति किञ्चित् वाक्यं वर्तते क्वचित् प्रयुक्तमस्ति अत्र मणि इति मणि इव मणिः मणि मणि इव मणि इव इति सन्धिकार्यं कृतमस्ति इति भाति मणि इव मणि इव अत्र मणि इति द्विवचनं एवञ्च द्विवचनप्रत्ययस्य प्रगृह्यसंज्ञा वर्तते इत्यतः तस्मात् अचि परे प्रकृतिभावः भवेत् अतः मणि इव मणीव इति रूपं भवितुं नार्हति एवञ्च मणिवोष्ट्रस्य इति प्रयोगः कथं सिद्ध्यति अत्र प्रकृतिभावः न कृतः इति भाति मणिवोष्ट्रस्य इति प्रयोगः कृतः अतः अयं प्रयोगः कथं सिद्ध्यति इति प्रश्नः अतः उच्यते अत्र इव इति अव्ययं न किन्तु व इति अन्यत् अव्ययमस्ति तस्य प्रयोगः अतः अत्र प्रकृतिभावस्य प्राप्तिरेव नास्ति मणि व इव इति नास्ति अत्र इव इति प्रसिद्धम् अव्ययं किन्तु इव इत्यस्य यः अर्थः तस्मिन्नेव अर्थे अस्मिन् वाक्ये व इति अव्ययं प्रयुक्तम् अस्ति व इति अव्ययं चेत् अत्र सन्धिकार्यस्य अथवा प्रकृतिभावस्य प्रसक्तिः नास्ति एवञ्च मणि वोष्ट्रस्य लम्बेते इति प्रयोगः समीचीनः इति उदाहरणं मणि वोष्ट्रस्य लम्बेते अतः मणि इव इति विभागो न मणि व मणि वोष्ट्रस्य लम्बेते प्रियौ वत्सतरौ मम इत्यत्र तु इवार्थे वशब्दः वा शब्दो वा भोज्यः व अथवा वा अव्ययद्वयमस्ति अत्र इवार्थे वशब्दः अथवा वा शब्दः तस्मात् प्रकृतिभावस्य प्रसक्तिरेव नास्ति अतः अयं प्रयोगः समीचीनः एव कुत्रत्यं वाक्यं न ज्ञायते क्वचित् काव्ये विद्यमानं वाक्यं स्यात् अस्तु श्रोतुं न शक्यते वा कैश्चित् श्रोतुं न शक्यते इति उच्यमानमस्ति अस्तु अस्तु तर्हि एवञ्च अत्र अयं प्रयोगः समीचीनः एव इव इवार्थे अन्यत् अव्ययं प्रयुक्तमस्ति इत्येव अग्रिमं सूत्रं वर्तते महाभारतम् इति कस्मिंश्चित् दत्तम् इति लिखितं महाभारते स्यात् इति स्यात् सामान्यतः नाम दीक्षितः विभिन्नेभ्यः ग्रन्थेभ्यः प्रयोगम् आनयन्ति बहुत्र एतादृशं लभ्यते यत्र विशेषः अस्ति तत्र प्रयोगमानीय
चर्चां कुर्वन्ति किम् एतादृशः प्रयोगः समीचीनः उत न इति. अग्रिमं सूत्रम् अदसो मात् इदमपि परगृह्यसंज्ञा विधायकं सूत्रम्. अदस् शब्दः वर्तते प्रसिद्धः अदसः मात् एवञ्च अदस् शब्दस्य अत्र अदसः अवयवः अदसः इति षष्ठीविभक्तिः अदसः अवयवः मकारः अदसः मात् अदशब्दस्य अवयवात् मकारात् परौ ईदूतौ प्रगृह्यौ स्तः इति सूत्रस्य अर्थः. अस्मात् इति उक्तम् अस्मात् इत्यनेन सूत्रे यदुक्तं तत् स्वीकरणीयम् अदसः मात् इति. अदशब्दस्य अवयवः यः मकारः तस्मात् परौ ईदूतौ ईकारः ऊकारः ईदूतौ प्रगृह्यौ स्तः प्रगृह्यसंज्ञां प्राप्नुतः. उदाहरणार्थम् अमी इदम् अदशब्दस्य रूपम् अदशब्दस्य प्रथमाभक्तौ बहुवचने अमी इति रूपं भवति. एवञ्च अत्र अदशब्दस्य अवयवः यः मकारः अमी इत्यत्र मकारः वर्तते अयम् अदशब्दस्य अवयवः. अदशब्दस्य अवयवः यः मकारः तस्मात् परः ईकारः अत्र अमी इत्यत्र तस्य ईकारस्य प्रगृह्यसंज्ञा. एवञ्च तस्मात् अचि परे प्रकृतिभावः अतः अमी ईशाः अत्र सन्धिकार्यं न भवति. एवम् ऊकारस्य उदाहरणं दत्तं रामकृष्णौ अमू आसाते अत्र अमू द्विवचने अमू इति रूपं बहुवचने अमी इति रूपम्. अमू इत्यत्र अदशब्दस्य मकारः वर्तते तस्मात् ऊकारः अस्ति अतः अस्य ऊकारस्य प्रगृह्यसंज्ञा. तस्मात् अचि परे प्रकृतिभावः अमू आसाते अत्रापि सन्धिकार्यं न भवति. अमी ईशाः रामकृष्णौ अमू आसाते उदाहरणद्वयं दत्तम्. अस्तु इदानीम् अत्र कश्चन प्रश्नः. पूर्वस्मिन् सूत्रे ईदूदे द्विवचनं प्रगृह्यम् इत्यत्र ईत् ऊत् एत् इति पदत्रयमासीत् ईकारः ऊकारः एकारः ईदूदे दन्तम् इत्यर्थः कृतः. इदम् अग्रिमं सूत्रम् अदसो मात् इति. अत्र अर्थ वृत्तौ किम् अस्ति अस्मात् परौ ईदूतौ इत्येव अस्ति. एकारस्य उल्लेखः न दृश्यते. किमर्थम् एकारः न उल्लिखितः अनुवृत्तिः चेत् यतः समस्तं पदमस्ति ईदूदे इति समस्तं पदमस्ति सम्पूर्णस्य अनुवृत्तिः अत्र भवेत्. किमर्थम् एका एत् इत्यस्य अनुवृत्तिर्नास्ति अत्र इति प्रश्नः. तदर्थमुच्यते अस्मिन् सूत्रे मात् इत्यस्ति अदसः मात् एवञ्च मकारात् एकारः अदशब्दे कुत्रापि न दृश्यते. मकारात् ईकारः भवितुमर्हति मकारात् ऊकारः भवितुमर्हति किन्तु मकारात् एकारः अदशब्दे कदापि न भवति. अतः अस्मिन् सूत्रे अदसः मात् इति उक्तत्वात् मकारात् यः ईकारः ऊकारः इति अर्थः वक्तव्यः. एवमेव मकारात् यः एकारः इति अर्थः वक्तव्यः. तादृशम् उदाहरणमेव न लभ्यते इत्यतः अत्र एत् इत्यस्य अनुवृत्तिः न कृता. यदि अस्मिन् सूत्रे मात् इति पदं नास्ति तर्हि एकारस्य अनुवृत्तिः भवितुमर्हति. अतः एव अत्र उक्तं मात् किं मात् इति पदं किमर्थम् अदसः इत्येव भवतु. अदसः अवयवः यः ईकारः ऊकारः
तस्य प्रगृह्य संज्ञा इत्येव भवतु। मात इति किमर्थम् उक्तम् इति चेत् यदि मात इति न उच्यते तर्हि एति इत्यस्यापि अनुवृत्तिः भवति पूर्वस्मात् सूत्रात्। उदाहरणम् अस्ति वा? अस्ति। कुत्र? अमुके अत्र इति उदाहरणम्। अमुके इत्यत्र अदश् शब्दः एव, किन्तु तत्र अकच् इति कश्चन प्रत्ययः, एवं च अकच् प्रत्ययः अत्र कृतः अस्ति। तत्र अव्यय सर्वनाम्नाम् अकच् प्राप्तेः इति किञ्चित् सूत्रमस्ति, सूत्रस्य अर्थं पश्यन्तु। इदं तज्जितप्रकरणे विद्यमानं सूत्रम्, अव्यय सर्वनाम्नाम् अकच् प्राप्तेः इति। अदस् सर्वनाम शब्दः वर्तते, अतः अकच् इति कश्चन प्रत्ययः भवति। एवञ्च अकच् प्रत्ययः भवति चेत् अमुके, अत्र ककारः अकच् प्रत्ययस्य च अमुके इति रूपं सिद्ध्यति। प्रक्रियाम् इदानीं न दर्शयामि, अग्रे सुबन्ते प्रक्रिया भवत्येव। एवञ्च अमुके इति रूपं सिद्ध्यति। अमुके इति प्रथमाभक्तौ बहुवचने रूपम्। एवञ्च अत्र अधः शब्दः एव, अधः शब्दस्य अवयवः एकारः। यदि मात् इति पदं नास्ति अस्मिन् सूत्रे तर्हि सूत्रस्य अर्थः कः भवेत्? अधः शब्दस्य अवयवः यः ईकारः, ईत् ऊत् एत्, तस्य प्रगृह्य संज्ञा इति अर्थः वक्तव्यः। अत्रापि अधः शब्दस्य अवयवः एकारः इत्यतः अस्य एकारस्य प्रगृह्यसंज्ञायाम् अचि परे प्रकृतिभावः स्यात् तन्नेष्टम्। अतः मात् इति पदं योजितम्। मात् इति पदे योजिते अस्मिन् उदाहरणे ककारात् परः एकारः न तु मकारात्, अतः तादृशम् उदाहरणमेव मकारात् परस्य एकारस्य उदाहरणमेव न लभ्यते, अतः अनुवृत्तिः अपि न भवति प्रयोजनाभावात्। यदि मात् इति पदं नास्ति तर्हि अनुवृत्तिः भवति, तादृशम् उदाहरणं लभ्यते इत्यतः। मात् इति पदं यदि सूत्रे वर्तते तर्हि प्रयोजनाभावात् एत् इत्यस्य अनुवृत्तिः नास्ति। अतः अमुकेत्र इत्यस्मिन् उदाहरणे प्रकृतिभावः न भवति। एवञ्च वृत्तिः लिखिता अस्मात् परौ ईदूतौ, मात् इति पदम् अस्ति इति कारणात् ईदूतौ इत्येव लिखितम्। ईदूतौ प्रविष्टौ स्तः, अमी ईशाः रामकृष्णौ अमू आसाते। मात् किं, मात् इति पदं किमर्थम् अस्मिन् सूत्रे? यदि इदं पदं नास्ति अमुके अत्र अमुकेत्र अत्रापि प्रकृतिभावः स्यात्। मात् इति पदे योजिते तु एत् इत्यस्य अनुवृत्तिरेव न भवति प्रयोजनाभावात्, अतः अमुकेत्र इत्यस्मिन् उदाहरणे प्रकृतिभावः नास्ति, पूर्वरूपसन्धिः भवति। स एव अग्रिमे पृष्ठे उक्तम् असति मात् ग्रहणे एकारः अपि अनुवर्तेत। असति मात् ग्रहणे असति, मात् इति पदं सूत्रे न योजितं चेत् एकारः अपि अनुवर्तेत, एत् इत्यस्य अनुवृत्तिः स्यात्। इदानीं तु एकारस्य अनुवृत्तिः न भवति मात् इति पदस्य योजितत्वात्। अस्तु, एकः अंशः अत्र अकच् प्रत्ययः अन्ते न भवति, प्रायः सर्वेपि प्रत्ययाः अन्ते भवन्ति, किन्तु अयं तु अन्ते न भवति मध्ये भवति। अयं कश्चन विशेषः अस्य प्रत्ययस्य, मध्ये नाम टेः पूर्वम्। अदस् इति शब्दः चेत् अदस् अत्र किसंज्ञा अस् इत्यस्य, एवञ्च अस् इत्यस्मात् पूर्वं कच् प्रत्ययः भवति, टेः प्राक् कच् प्रत्ययः। एवञ्च मध्ये भवति इत्यतः तत्र काचित् परिभाषा अस्ति, तन्मध्यपतिताः तद्ग्रहणेन गृह्यन्ते।
तन्मध्य पतिताः, तन्मध्य पतिताः, तद्ग्रहणेन गृह्यन्ते। तन्मध्य पतिताः तद्ग्रहणेन गृह्यन्ते इति काचित् परिभाषा। अत्र अकच् प्रत्ययः अदश् शब्दस्य मध्ये पतितः, टेः पूर्वं कृतः, अतः अदस् इत्यनेन अकच् प्रत्ययसहितस्य अदसः अपि ग्रहणं भवति। तद्ग्रहणेन इत्यनेन अदस् ग्रहणेन यस्मिन्नपि सूत्रे अदस् शब्दः गृहीतः चेत् तेन अकच् विशिष्टस्य अदसः अपि ग्रहणं भवति। तन्मध्य पतिताः तद्ग्रहणेन गृह्यन्ते इति काचित् परिभाषा। अतः अयम् यद्यपि अत्र अकच् प्रत्ययः अस्ति तथापि अयम् अन्यः शब्दः इति न परिगण्यते, अयम् अदस् शब्दः एव। अमु इत्यत्र पूर्वस्य सूत्रस्य प्रसक्तिः अस्ति खलु? एवम् अत्र अत्र कश्चन विशेषः अस्ति वस्तुतः तदर्थं मदशब्दस्य प्रक्रिया ज्ञातव्या भवति। अतः किञ्चित् नाम पुनः पश्यन्तु, यदा अदशब्दस्य प्रक्रियां जानीमः तदा स्पष्टं भवति। अत्र अदशब्दे अमु इति तत्र मकारः वर्तते, पुनः ऊकारः अस्ति। इदं सर्वम् असिद्धकाण्डे उक्तम्, अतसोऽसे दादुदो महा इति सूत्रं वर्तते, तेन सूत्रेण अत्र उत्त्वं मत्त्वं सर्वं क्रियते, तत्सर्वम् असिद्धम्। असिद्धम् इत्यतः पूर्वेण सूत्रेण न प्राप्तम्, अतः पुनः इदं सूत्रम् आरब्धम्। अत्र आरम्भसामर्थ्यात् अमु इत्यत्र प्रवेशसंज्ञा भवति इति, अतः अत्र पुनः अदशब्दस्य विषये उक्तमस्ति। अत्र प्रक्रियाकाले उत्त्वं मत्त्वं सर्वम् असिद्धकाण्डे उक्तमस्ति, अतसो से धातुदोमः इति सूत्रं। तद्विषये पुनः वयं तत् सूत्रम् अग्रे पठामः सुबन्तप्रकरणे। अतः प्रश्नः कृतः, अतः उक्तं पूर्वेण सूत्रेण भवितुं नार्हति, ईदूदे द्विवचनं प्रविश्यम् इत्यनेन अमू आसादे इत्यत्र प्रविशसंज्ञा न प्राप्ता मत्त्वस्य उत्त्वस्य असिद्धत्वात्, अतः इदं सूत्रम् आरब्धम्। अस्तु, अग्रिमं सूत्रं प्रकृतिसंज्ञाविधायकं शे इति। शे इत्यस्य प्रकृतिसंज्ञा वर्तते इत्यर्थः। शे इति कश्चन आदेशः, अस्य आदेशस्य प्रकृतिसंज्ञा अनेन सूत्रेण विधीयते, अयं प्रगृह्यः स्यात्। शे इति आदेशः छन्दसि वेदे एव भवति, लोके अस्य प्रयोगः नास्ति। छन्दसि अयम् आदेशः विधीयते, सुप्रत्ययानां स्थाने अयम् आदिश्यते। अतः एव तत्र उदाहरणम् अग्रे अस्ति, अस्मे इन्द्रा बृहस्पति इति वैदिकम् उदाहरणमेव दत्तम्। अत्र अस्मभ्यम् इति आसीत् वस्तुतः, अस्मद्शब्दः भ्यस् इति प्रत्ययः, भ्यस् इत्यस्य स्थाने शे इति आदेशः भवति। अस्तु, अस्मभ्यम् इति वस्तुतः लोके चेत् अस्मभ्यम् इति रूपं भवेत्, किन्तु भ्यस् इत्यस्य स्थाने शे इति आदेशः,
अतः अस्मे इति रूपं सिद्ध्यति अस्मभ्यम् इत्यर्थः। अस्य शे इति आदेशस्य प्रगृह्यसंज्ञा वर्तते अतः अत्र संधिकार्यं न भवति। अस्मे इन्द्रा बृहस्पति शे इत्यस्य प्रगृह्यसंज्ञा अस्ति अचि परे संधिकार्यं नास्ति। अस्तु अत्र लोके अस्य प्रयोगः भवितुम् अर्हति किन्तु पदपाठे इदानीम् अस्मे इन्द्रा बृहस्पति इति वैदिकं वाक्यं चेत् अस्य पदपाठे अस्मे इति इत्येवं पदविभागं कुर्वन्ति पदपाठकाले, तदा अत्रापि प्रकृतिभावः भवत्येव। यद्यपि इदं वैदिकं वैदिकः प्रयोगः न, अतः पदपाठः वैदिकः इति न स्वीक्रियते, लौकिकः प्रयोगः इत्येव स्वीक्रियते। किन्तु अत्र पदपाठकाले अस्मे इति पदस्य यतः वेदे विद्यमानपदानामेव विभागः पदविभागः प्रदर्श्यते पदपाठे च, अतः अस्मे इति पदं पदपाठे भवत्येव। अतः अस्मे इति इत्यत्रापि अनेन सूत्रेण प्रगृह्यसंज्ञा भवति। अस्तु अतः अयम् आदेशस्तु छन्दसि एव, शे इति आदेशः छन्दसि एव भवति। अतः अयं प्रगृह्यः स्यात् अस्मे इन्द्रा बृहस्पति इति उदाहरणम्। अग्रिमं सूत्रं निपात एकाच् नाम् अनेनापि प्रगृह्यसंज्ञा विधीयते। एकाच् निपातः इत्युक्तं, निपातः इति काचित् संज्ञा व्याकरणशास्त्रे। पूर्वम् अस्माभिरेकं सूत्रं दृष्टम् इति चिन्तयामि, प्राग्रीश्वरान् निपाताः इति सूत्रमस्ति अष्टाध्यायी, तत्र बहूना निपातसंज्ञा वर्तते। प्राग्रीश्वरात् निपाताः इति अधिकारसूत्रम्, एवञ्च तस्मात् सूत्रादारभ्य अधिरीश्वरे इत्यन्तं यावत् बहूनि सूत्राणि वर्तन्ते। तत्र ये उक्ताः ते निपातसंज्ञां प्राप्नुवन्ति, एवञ्च बहूनां निपातसंज्ञा अस्ति, तत्र अष्टाध्याय्यां द्रष्टुं शक्नुवन्ति। किन्तु अत्र किम् उच्यते इति चेत् एकाच् निपातः। एकाच् इत्यत्र एकः अच् एकाच् इति कर्मचारयसमासः, अत्र द्विधा विग्रहवाक्यं भवितुम् अर्हति। एकः अच् यस्य सः एकाच् इत्यपि वक्तुं शक्यते बहुव्रीहि समासश्चेत्, किन्तु सः अर्थः अत्र मेष्टः। यदि एकः अच् यस्य सः इति वदति चेत् तदा च इति किञ्चित् अव्ययमस्ति, अत्र एकः एव अच् वर्तते, किन्तु अन्यः हल् चु अ च, अतः अयमपि एकाच् भवति। किन्तु एतादृशः अत्र न इष्टः अस्मिन् सूत्रे, एकः अच् यस्य सः एकाच् न अत्र, किन्तु एकः च असौ अच्च एकाच् इति कर्मधारयसमासः, एवञ्च एकः एव भवेत् सः अच् भवेत्, एकः एव वर्णः एकः एव भवेत् सः अच् भवेत्। तस्य तादृशस्य निपातस्य प्रगृह्यसंज्ञा अनेन सूत्रेण भवति। अतः एकः एकः अच् इति विभज्य दत्तम्, अतः एकोज् निपातः आङ् वर्जः प्रगृह्यः स्यात्। अनाङ् इत्यस्ति आङ् वर्जः इति अतः वृत्तो विचितम्, आङ् इति कश्चन निपातः वर्तते तं निपातं विहाय। आङ् इत्यत्र ङकारस्य इत्संज्ञा अस्ति अतः आ इत्येव अवशिष्यते, एवञ्च अयम् एकः अच् एकः एव अस्ति आ इति अयम् अच् अतः एकाच् निपातः भवितुम् अर्हति। अतः प्रगृह्यसंज्ञायां प्राप्तायाम् अनाङ् इति निषेधः, आङ्गः प्रगृह्यसंज्ञा नास्ति इति। कस्य अस्ति इति उदाहरणं दत्तम्, इ इति किञ्चित् उदाहरणम्, इ इति कश्चन निपातः, तत्र निपातसंज्ञा केषाम् अस्ति, तत्र चादिषु चादयः इति केचन वर्तन्ते, बहवः गणाः पठिताः वर्तन्ते, तत्र द्रष्टव्यम्। एवञ्च इ इति चादिषु वर्तते, इ इति निपातः विस्मये विस्मयार्थे अस्ति, इ विस्मये इति लिखितम्,
एवञ्च अस्य इ इत्यस्य प्रगृहसंज्ञा वर्तते अतः अस्मात् अचि परे प्रकृतिभावः भवति उदाहरणम् अत्र वर्तते इ इन्द्र इदम् आश्चर्यम् ओ इन्द्रः इति इन्द्रः इति विस्मये एवञ्च अस्य इ इत्यस्य प्रविशसंज्ञा वर्तते इति कारणात् अत्र सवर्णदीर्घसन्धिः नास्ति ईन्द्रः इति न भवति एवम् उ इति निपातः वर्तते वितर्के उ उमेशः इति उदाहरणम् अत्र दत्तं किम् अयम् उमेशः उत न इति एवं विचारः स एव वितर्कः इति कथ्यते वितर्के उ इत्यस्य उ इति निपातः तस्य अर्थः वितर्कः अतः प्रगृहसंज्ञा वर्तते प्रगृहसंज्ञा अस्ति इति कारणात् अत्र प्रगतिभावः अस्तु एवम् अन्ये के सन्ति इति तत्र अधिकारः द्रष्टव्यः प्राग्रीश्वरनिपातः इति उक्तं मया तत्र बहूनि सूत्राणि वर्तन्ते निपातसंज्ञा विधायकानि एवञ्च निपातेषु यः एकः अच् एकः एव भवेत् सः अच् भवेत् एकाच् तस्य प्रगृहसंज्ञा वर्तते निपातानाम् अर्थः भवन्तः अन्यत्र कदाचित् कौमुद्याम् अत्र अव्ययप्रकरणम् इत्यस्ति सिद्धान्तकौमुद्यां प्रथमे भागे तत्रापि निपातानाम् अव्ययानाम् अर्थं वदन्ति अन्यथा अव्ययकोशः इति कश्चन ग्रन्थः अस्ति आर्कैव्मध्ये लभ्यते तत्रापि अव्ययानाम् अर्थं तस्य उदाहरणं च द्रष्टुं शक्नुवन्ति एवम् अन्येपि अर्थाः स्युः एतेषां वर्तन्ते अन्येपि इ उ एतेषाम् अन्येपि अर्थाः सन्ति तत्सर्वं अव्ययकोशेषु अव्ययकोशः इति कश्चन ग्रन्थः अस्ति तत्र एव द्रष्टुं शक्नुवन्ति इदानीम् अनाम् इति उक्तम् आङः प्रगृहसंज्ञा नास्ति इति अत्र निपातद्वयमस्ति आङ् इत्येकः निपातः वर्तते आ इति अन्यः कश्चन निपातः वर्तते आङ् इत्येकः आ इत्यपरः एवञ्च आङः एव प्रगृहसंज्ञा नास्ति इत्युक्तम् अतः आ इत्यस्य प्रगृहसंज्ञा अस्त्येव अनाङ् इति सूत्रे उक्तं स्पष्टतया अतः आङः प्रगृहसंज्ञा नास्ति आ इत्यस्य प्रगृहसंज्ञा वर्तते तर्हि आङः कः अर्थः आ इत्यस्य कः अर्थः इति प्रश्नः भवति तत्तु अत्रैव उक्तम् अनयोः अर्थभेदः वर्तते आङः अपि आङः अर्थः अन्यः आ इत्यस्य अर्थः अन्यः आ इत्यस्य कः अर्थः इति आदौ वदन्ति अत्र वाक्यं पठामि अनाम् इत्युक्तेः अङिदाकारः प्रगृह्यः एव अनाङ् इति सूत्रे उक्तम् अतः अङित् यः ङित् न तादृशः आकारः आ इति यः निपातः वर्तते सः प्रगृह्यः एव तस्य तु प्रगृहसंज्ञा अस्ति एव आङः एव प्रगृहसंज्ञा नास्ति अनाङ् इत्युक्तेः सूत्रे इति उक्तेः अङिदाकारः यः आकारः न ङित् सः प्रगृह्यः एव उदाहरणं दत्तम् आ इत्यस्य उदाहरणं दत्तम् आ एवं नु मन्यसे आ एवं किल तत् अर्थद्वये आ इति निपातः वर्तते किं तदर्थद्वयं वाक्यस्मरणयोः इति वदन्ति वाक्यं पुनः स्मरणम् इति अर्थद्वयम् तत्र प्रथमम् उदाहरणम् आ एवं नु मन्यसे कः अर्थः अस्य वाक्यस्य इति चेत् ओ पूर्वं भवता एवमुक्तम् इदानीम् एवं चिन्तयति भवान् इत्यर्थे आ एवं नु मन्यसे पूर्वं तु एवमुक्तम् इदानीम् एवं मन्यसे इति एवञ्च पूर्वं किमपि तत्र पूर्वप्रक्रान्तवाक्यार्थः पूर्वं कश्चित् वाक्यमासीत् तस्य कश्चन अर्थः आसीत् सः अर्थः न अन्यः कश्चन अर्थः इदानीम् उच्यमानः अस्ति तस्मिन् अवसरे इदं वाक्यं प्रयुज्यते आ एवं नु मन्यसे इति एवञ्च
अस्मिन् अर्थे नाम पूर्वं यत् वाक्यं पूर्वं यः वाक्यार्थः आसीत् तस्य अन्यथात्वं सः अर्थः न इति द्योतयितुम् अत्र आ इति निपातः प्रयुक्तः अयम् एकः अर्थः आ इत्यस्य द्वितीयः अर्थः स्मरणे आ एवं किल तत् इति स्मरणद्योततः अत्र आ इति निपातः एवञ्च अर्थद्वये आ इति निपातः प्रयुज्यते आ एवं नु मन्यसे आ एवं किल तत् अन्यत्र अर्थद्वये आ इति निपातः अतः अस्य आ इत्यस्य प्रकृतिसंज्ञा वर्तते तस्मात् प्रकृतिभावः भवति आ एवं कार्यं न भवति आ एवं किल अत्रापि सन्धिकार्यं न भवति वृत्तिसन्धिर्नास्ति किन्तु आङ्गः कः अर्थः इतः परं वदन्ति ङित्तु न प्रगृह्यः आङ् इति यः निपातः वर्तते सः प्रगृह्यः न तस्य के अर्थाः इति चेत् एकः अर्थः ईषदुष्णम् ओष्णम् इति उदाहरणं दत्तम् ईषत् ईषदर्थे वर्तते अल्पम् ईषत् इत्यर्थे आङ् इति निपातः वर्तते अतः ईषदुष्णम् इत्यर्थे ओष्णम् इति पदम् आ उष्णम् आ उष्णम् ओष्णम् अत्र आ इत्यस्य ईषत् इत्यर्थः यत् ईषदुष्णम् इत्यर्थः ओष्णम् इत्यस्य अत्र आङ् इति निपातः इत्यतः प्रगृहसंज्ञा नास्ति तस्मात् सन्धिकार्यं भवति अतः गुणसन्धिः ओष्णम् इति रूपम् वाक्यस्मरणयोः अङित् इति लिखितं वाक्ये स्मरणे च अङित् ङित् न अर्थद्वये यः आकारः सः ङित् न अन्यस्मिन् अर्थे ङित् अर्थात् आङ् इति मन्तव्यम् अत्र कश्चन श्लोकः वर्तते तं श्लोकं जानीमः चेत् सुलभं भवति अत्र व्याख्याने अयं श्लोकः दत्तः अत्र अधः अस्ति ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं इदं विद्यात् वाक्यस्मरणयोरङित् इति च ईषदर्थे ईषदर्थस्य उदाहरणं ग्रन्थे दत्तम् ईषदुष्णम् ओष्णम् इति ईषदर्थे क्रियायोगे क्रियायोगः नाम अत्र गच्छति आगच्छति आगच्छति इत्यत्रापि आम् इत्येव निपातः उपसर्गसंज्ञा अपि अस्ति तस्य निपातत्वमपि अस्ति यतः निपातप्रकरणे एव उपसर्गाः अपि पठिताः ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधो मर्यादा इति कश्चन अर्थः अभिविधिः इति कश्चन अर्थः कः भेदः अनयोः इति चेत् सामान्यतः तेन विना मर्यादायाः विवरणं तेन विना इति क्रियते तेन विना मर्यादा तेन सह अभिविधिः तेन विना तेन सह इति अर्थभेदः तेन विना इति मर्यादा तेन विना तेन सह अभिविधिः अत्र उदाहरणं वक्तव्यं चेत् आसमुद्रम् इति किञ्चित् पदम् आसमुद्रम् अत्र समुद्रं विहाय आसमुद्रं देशः इति वाक्यं कृतं चेत् समुद्रं विहाय तेन विना समुद्रेण विना देशः इति यदि इष्टः इति वक्तव्यं तर्हि तदा मर्यादार्थः भवति आसमुद्रं देशः देशे समुद्रः नान्तर्भवति समुद्रपर्यन्तं देशः वर्तते देशस्य भागः समुद्रः न तदा तेन विना इत्यर्थः मर्यादार्थे आङ्गः प्रयोगः आसमुद्रं देशः अर्थात् समुद्रं विना देशः वर्तते तेन विना समुद्रेण विना देशः वर्तते अतिविधिः नाम तेन सह
उदाहरणार्थम आबालम आबालम हरिभक्ति बालमपि अंतर्भाव्य हरिभक्ति वर्तते बालम तेन विना बालेन विना इति अर्थो न बालेन सह बालमपि अंतर्भाव्य सर्वेषां तत्र तस्य पितरो पितामह सर्वेषामपि हरिभक्ति वर्तते अयम अर्थः अभिविधिः इति कथ्यते आंगः मर्यादा इति कश्चन अर्थः तेन विना इति तस्य विवरणम् अभिविधिः इति अन्यः अर्थः इति अर्थद्वयम् अस्ति संहत्य चत्वारः अर्थः ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधो चतुर्षु अर्थेषु यः आकारः प्रयुज्यते सः ङित् आकारः अर्थात् आङ् इति निपातः इति मन्तव्यम् वाक्ये स्मरणे च यः आकारः प्रयुज्यते सः अङित् सः ङित्न अतः वाक्ये स्मरणे च आकारः प्रयुक्तः चेत् तस्य प्रगृह्यसंज्ञा वर्तते अतः प्रकृतिभावः भवति एतेषु अर्थेषु ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधौ यः आकारः वर्तते सः ङित् इति कारणात् तत्र प्रकृतिभावः न भवति इति कश्चन विशेषः आभानुवासरं पाठयति इति नथिंग टू डू विथ इत्संज्ञा इत्संज्ञा अस्त्येव आङ् इत्यत्र नकारस्य इत्संज्ञा अस्ति किन्तु नकारस्य इत्संज्ञा अस्ति इति कारणेन भेदः न ज्ञायते आ अन्ततो गत्वा आ इत्येव उच्यते प्रयोगकाले तु आङ् आ अनयोः कः भेदः इति न ज्ञायते अतः अर्थमाश्रित्य भेदः उक्तः चतुर्षु अर्थेषु आङ् प्रयुज्यते अर्थद्वये आ प्रयुज्यते आ इति निपातः चेत् तदा सन्धिकार्यं भवति आङ् इति आ इति निपातश्च सन्धिकार्यं न भवति आङ् इति निपातः चेत् सन्धिकार्यं भवति इति भेदः दर्शितः तत्र क्रियायोगस्य उदाहरणं न स्पष्टम् इत्युक्तम् अन्यद् उदाहरणम् इतोपि वदामि चेत् सन्धिकार्यं यत्र भवति कारशं दर्शनीयं चेत् गच्छति इति लट्लकारे लङ्लकारः अगच्छत् इति भवति गच्छति अगच्छत् इति लङ्लकारः इदानीम् आगच्छति इति अपि प्रयोगः वर्तते आगच्छति अत्र आङ् इति उपसर्गः तस्यैव निपातसंज्ञा अपि अस्ति आगच्छति इत्यस्य लङ्लकारे किं रूपं भवति आ अगच्छत् इति आदौ लेखनीयम् आ अगच्छत् आगच्छत् आ अगच्छत् अत्र सन्धिकार्यं भवति आगच्छत् अत्र अयम् आकारः आङ्गः आकारः अतः अस्य प्रगृह्यसंज्ञा न भवति प्रगृह्यसंज्ञा नास्ति इति कारणात् अचि परे सन्धिकार्यम् अस्ति एव अतः सवर्णदीर्घसन्धिर्भवति आगच्छत् इति रूपं सिद्ध्यति यदि प्रगृह्यसंज्ञा वर्तते तर्हि एवं रूपं न भवति आ अगच्छत् इति वक्तव्यं स्यात् इदं क्रियायोगस्य उदाहरणं गम इति धातुः क्रिया क्रियया योगः क्रियावाचिनः धातवः भवन्ति धातुना योगः इति अर्थः अस्तु
एवञ्च ईषदर्थे क्रियायोगे मर्यादायां मर्यादायाम् अभिविधौ मर्यादाभिविधौ च यः एतम् आतम् एतादृशम् आकारं नितं विद्यात् अयं नित् आकारः इति जानीयात् वाक्यस्मरणयोः वाक्ये स्मरणे च यः आकारः सः अङित् सः आकारः नितन यः अङित् तस्य प्रकृतिसंज्ञा वर्तते यः नित् तस्य प्रयोगसंज्ञा नास्ति इति विशेषः अस्तु अग्रिमं सूत्रं प्रयोगसंज्ञा विधायकं ओत् इति ओदन्तः निपातः प्रयोग्यः स्यात् निपातः इति पूर्वस्मात् सूत्रात् वर्तते ओत् निपातः ओदन्तः निपातः ओकारान्तः निपातः प्रयोगसंज्ञां प्राप्नोति उदाहरणार्थम् अहो इति कश्चन निपातः अयम् ओकारान्तः अस्ति ओकारान्तः निपातः इत्यतः अस्य प्रयोगसंज्ञा तस्मात् अचि परे सन्धिकार्यं न भवति अस्तु अन्ये के सन्ति इति तत्र अन्वेष्टव्यं निपातगणे तत्र चादेः वर्तन्ते समूहे अन्वेष्टव्यं भवति के सन्ति तेषां कः अर्थः इति एकम् उदाहरणमेव अत्र दत्तम् आङ् आ इति निपातद्वयम् अनयोः यः अङित् तस्य प्रयोगसंज्ञा इति सारः आम् सम्यक् उक्तम् अनयोः यः अङित् तस्य प्रयोगसंज्ञा अतः तत्र सन्धिकार्यं न भवति अस्तु एवञ्च ओत् ओदन्तः निपातः प्रयोग्यः स्यात् अहो ईशाः इत्येकम् उदाहरणं दत्तम् अग्रिमं सूत्रं सम्बुद्धौ शाकल्यस्य इतौ अनार्षे इदमपि प्रयोगसंज्ञाविधायकं सूत्रम् सम्बुद्धौ इति सप्तमी भक्तिः वर्तते इयं सप्तमी निमित्तसप्तमी सप्तमी पूर्वमपि प्रायः निमित्तसप्तमी इति पदं प्रयुक्तम् निमित्तसप्तमी इति काचित् वर्तते अधिकरणे सामान्यतः सप्तमी प्रयुज्यते किन्तु निमित्तसप्तमी इति अपि वर्तते एवञ्च सम्बुद्धौ इति निमित्तसप्तमी एवञ्च सम्बुद्धिः निमित्तं भवेत् अतः एव वृत्तौ लिखितं सम्बुद्धिनिमित्तकः इति कः सम्बुद्धिनिमित्तकः ओकारः ओकारः सम्बुद्धिं निमित्तीकृत्य भवेत् सम्बुद्धिः नाम का इति प्रश्नः सम्बुद्धिः इति व्याकरणशास्त्रे काचित् संज्ञा कस्य सम्बुद्धिसंज्ञा भवति सम्बोधने यः एकवचनप्रत्ययः तत्र सुप्रत्ययाः वर्तन्ते सु औ जस् इति अन्येपि सन्ति प्रथमविभक्तौ एते प्रत्ययाः भवन्ति सम्बोधनविभक्तौ रामः रामौ रामाः हे राम हे राम हे रामाः इति सम्बोधने सम्बोधने अपि एतयो प्रत्ययः सु औ जस् इत्येव प्रत्ययः तत्र प्रत्ययानां परिवर्तनं नास्ति किन्तु सम्बोधने यः एकवचनप्रत्ययः अस्ति अर्थात् सु इति एतस्य प्रत्ययस्य सम्बुद्धिः इति काचित् संज्ञा दीयते सम्बुद्धिः इति संज्ञा सम्बोधने सम्बोधने यः एकवचनप्रत्ययः प्रथमविभक्तौ न केवलं सम्बोधने सम्बोधने यः एकवचनप्रत्ययः एवञ्च द्विवचनप्रत्ययस्यापि नास्ति बहुवचनप्रत्ययस्यापि नास्ति यः एकवचनप्रत्ययः तस्य सम्बुद्धिः इति संज्ञा एकवचनं सम्बुद्धिः इति पाणिनेः सूत्रम् एकवचनं सम्बुद्धिः सम्बुद्धिनिमित्ततः ओकारः ओकारः सम्बुद्धिं निमित्तीकृत्य कृतः भवेत् तादृशः ओकारः उदाहरणं पश्यामः चेत् तदा स्पष्टं भवति तत्र विष्णो
इति इत्येवम् उदाहरणं दत्तम्। विष्णु इत्यत्र विष्णु शब्दः विष्णु तस्मात् संबोधन प्रथमाय सु इति प्रत्ययः विष्णु सु इति स्थिते सु प्रत्ययं निमित्तीकृत्य सु प्रत्यये परे संबुद्धौ सप्तमी संबुद्धौ सति किं भवति उकारस्य गुणः भवति तदा विष्णु इति रूपं सिद्ध्यति संबुद्धौ परे विष्णु इति रूपं सिद्ध्यति इदं तु अग्रे सुबन्त प्रक्रिया काले ज्ञायते विष्णु सु इति आसीत् संबोधन एकवचने किं भवति सु प्रत्ययं निमित्तीकृत्य अस्य गुणः भवति उकारस्य गुणः चेत् ओकारः विष्णु इति रूपं सिद्ध्यति अयम् ओकारः संबुद्धि निमित्तकः किमर्थं संबुद्धिं निमित्तीकृत्य संबुद्धौ परे इत्येव अस्ति कृतवृत्तौ अतः संबुद्धिं निमित्तीकृत्य अयम् ओकारः कृतः एवञ्च संबुद्धि निमित्तकः अयम् ओकारः संबुद्धि निमित्तकः ओकारः प्रगृह्यः विकल्पेन प्रगृह्यः भवति अवैदिके इतौ परे अनार्षे इतौ इत्यस्ति ऋषिः वेदः इति पूर्वम् उक्तम् अनार्षे इत्यस्य अवैदिके अवैदिके इतौ इति शब्दे परे अयम् ओकारः विकल्पेन प्रगृह्यसंज्ञां प्राप्नोति विष्णो इति स्थिते अत्र इति शब्दः वर्तते इति शब्दे परे अस्य ओकारस्य विकल्पेन प्रगृह्यसंज्ञा प्रगृह्यसंज्ञा वर्तते चेत् सन्धिकार्यं न भवति विष्णो इत्येव रूपं किन्तु विकल्पेन इत्यतः पक्षे सन्धिकार्यं भवितुम् अर्हति ओकारः वर्तते अतः एतोय वायावः इत्यनेन अवादेशः विष्णौ विष्णव इति विष्णविति इति एकं रूपम् अन्यदेकं सूत्रम् अस्माभिः अजन्त अच्छन्धौ दृष्टं लोपः शाकल्यस्य इति शाकल्यस्य मते वकारस्य विकल्पेन लोपः भवति तदा विष्ण इति तृतीयं रूपम् च रूपत्रयं भवितुमर्हति विष्णो इति सन्ध्यभावे विष्ण इति विष्णव इति एतोय वायावः विष्ण इति लोपशाकल्यस्य सूत्रेण वकारस्य लोपः अस्तु संबुद्धिनिमित्तकः ओकारः वा विकल्पेन प्रगृह्यः भवति अवैदिके इतौ परे विष्णो इति विष्ण इति विष्णविति रूपत्रयं दत्तम् अत्र विष्णो इति पदपाठे बहुत्र दृश्यते दीक्षितेन तदेव उदाहरणम् उद्धृतम् एवं पदपाठे अयं प्रयोगः अस्ति इति तदेव दत्तं भवेत् सम्यक् अनार्षे किं ऋषिः वेदः इत्युक्तम् अत्र वेदे चेत् इति शब्दे परे प्रगृह्यसंज्ञा नास्ति अर्थात् तत्र सन्धिः भवेदेव तस्य उदाहरणं दत्तं ब्रह्मबन्धो इति अब्रवीत् इदं वैदिकम् उदाहरणम् अत्र ब्रह्मबन्धो इति ओकारः वर्तते अयम् अपि ओकारः विष्णो इत्यत्र यथा ओकारः प्रगृह्य संबुद्धिनिमित्तकः एवं ब्रह्मबन्धुशब्दः अत्रापि ओकारः संबुद्धिनिमित्तकः संबुद्धिनिमित्तकः ओकारः अत्र प्रगृह्यः न भवति किमर्थं न भवति इदं वैदिकं वाक्यम् अतः अयम् अवैदिकः इति शब्दः न किन्तु वैदिकः इति शब्दः ब्रह्मबन्धो इति वैदिके इति शब्दे परे प्रगृह्यसंज्ञा नास्ति अतः एतोयवायावः इत्यनेन सन्धिकार्ये कृते ब्रह्मबन्धवित्यब्रवीत् इति रूपं सिद्ध्यति अस्तु अतः अनार्षे लौकिके वाक्ये एव इति शब्दे परे विकल्पेन प्रगृह्यसंज्ञा अस्तु इतोपि
कानिचन सूत्राणि अवशिष्टानि प्रायः श्वः समाप्यते समाप्य अग्रिम प्रकरणं प्रवेष्टुं शक्नुमः एवञ्च सर्वाणि एतानि सूत्राणि प्रगृह्य संज्ञा विधायकान्येव प्रगृह्य संज्ञा वर्तते चेत् तदा प्रकृतिभावः भवति मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।